मुकुन्दमाला स्तोत्रम्। ॐ श्री घुष्यते यस्य नगरे रङ्गयात्रा दिने दिने तमहं शिरसा वन्दे राजानं कुलशेखरम्। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोविदेति नाथेति नागशयनेति जगन्निवासेति आलापनं प्रतिपदं कुरु मे मुकुन्द। जयतु जयतु देवो देवकीनन्दनोऽयम् जयतु जयतु कृष्णो वृष्णिवंशप्रदीपः। जयतु जयतु मेघश्यामलः कोमलाङ्गः। जयतु जयतु पृथ्वीभारनाशो मुकुन्दः। मुकुन्दमूर्ध्ना प्रणिपत्य याचे भवन्तमेकान्तमियन्तमर्थम्। अविस्मृतिस्त्वच्चरणारविन्दे भवे भवे मेस्तु भवत्प्रसादात्। नाहं वन्दे तव चरणयोर्द्वन्द्वमद्वन्द्वहेतोः कुम्भीपाकं गुरुमपि हरे नारकं नापनेतुम्। रम्या रामा मृदुतनुलता नन्दनेनापि रन्तुम्। भावे भावे हृदय भवने भावयेयं भवन्तम्। नास्था धर्मेण वसुनिचये नैव कामोपभोगे यद्यद्भव्यं भवतु भगवन् पूर्वकर्मानुरूपम्। ये तत्प्रार्थ्यं मम बहुमतं जन्म जन्मान्तरेऽपि त्वत्पादाम्भोरुहयुगगता निश्चला भक्तिरस्तु। दिवि वा भुवि वा ममास्तु वासो नरके वा नरकान्तकप्रकामम्। अवधीरितशारदारविन्दौ चरणौ ते मरणेऽपि चिन्तयामि। कृष्ण त्वदीयपदपङ्कजपञ्जरान्तम् अद्यैव मे विशतु मानसराजहंसः। प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते। चिन्तयामि हरिमेव सन्ततं मन्दमन्दहसिताननाम्बुजम्। नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम्। करचरणसरोजे कान्तिमन्नेत्रमीने श्रममुषिभुजवीचिव्याकुले गाधमार्गे। हरिसरसि विगाह्यापीय तेजोजलौघम् भवमरुपरिखिन्नः खेदमद्य त्यजामि। सरसिजनयने सशङ्खचक्रे मुरभिदिमा विरमस्व चित्तरन्तुम्। सुखतरमपरं न जातु जाने हरिचरणस्मरणामृतेन तुल्यम्। माभिर्मन्दमनो विचिन्त्य बहुधा यामिश्चिरं यातनाः। नामेनः प्रभवन्ति पापरेपवः स्वामेननु श्रीधरः। आलस्यं व्यपनीय भक्तिसुलभं ध्यायस्व नारायणम्।
लोकस्य व्यसनापनोदनकरो दासस्य किं न क्षमः भवजलधिगतानां द्वन्द्ववाताहतानां सुतदुहितृकलत्रत्राणभारार्दितानां विषमविषयतो ये मज्जतामप्लवानां भवतु शरणमेको विष्णुपोतो नराणाम् भवजलधिमगाधं दुस्तरं निस्तरेयम् कथमहमिति चेतो मास्मगाः कातरत्वम् सरसिजदृशि देवे तावकी भक्तिरेका नरकभिधि निषण्णा तारयिष्यत्यवश्यम् तृष्णातो ये मदनपवनोद्धूतमोहोर्मिमाले दारावर्ते तनयसहजग्राह सङ्घाकुले च संसाराख्ये महति जलधौ मज्जतां नस्त्रिधामन् पादाम्भोजे वरद भवतो भक्तिनावं प्रयच्छ माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे माश्रौषं श्राव्यबन्धं तव चरितमपास्यान्यदाख्यानजातम् मास्मार्षं माधव त्वामपि भुवनपते चेतसा पह्नुवानान् मा भूवं त्वत्सपर्याव्यतिकररहितो जन्म जन्मान्तरेऽपि जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथाः श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाथोक्षजम् हे लोकाः शृणुत प्रसूतिमरणव्याधेश्चिकित्सामिमाम् योगज्ञाः समुदहरन्ति मुनयो यां याज्ञवल्क्यादयः अन्तर्ज्योतिरमेयमेकममृतं कृष्णाख्यमापीयताम् तत्पीतं परमौषधं वितनुते निर्वाणमात्यन्तिकम् हे मर्त्याः परमं हितं शृणुतवो वक्ष्यामि संक्षेपतः संसारार्णवमापदूर्मि बहुलं सम्यक् प्रविश्य स्थिताः नानाज्ञानमपास्य चेतसि नमो नारायणायेत्यमुं मन्त्रम् सप्रणवं प्रणामसहितं प्रावर्तयध्वं मुहुः पृथ्वीरेणुरनुः पयांसि कणिकाः फल्गुस्फुलिङ्गो लघुः तेजो निःश्वसनं मरुत्तनुतरं रन्ध्रं सुसूक्ष्मं नभः क्षुद्रा रुद्रपितामह प्रभृतयः कीटाः समस्ताः सुराः दृष्टे यत्र सतावको विजयते भूमावधूतावधिः बद्धेनाञ्जलिना नतेन शिरसा गात्रैः सरोमोद्गमैः कण्ठेन स्वरगद्गदेन नयनेनोत्कीर्णबाष्पाम्बुना
नित्यं त्वच्चरणारविन्दयुगलध्यानामृतास्वादिनाम् अस्माकं सरसीरुहाक्ष सततं सम्पद्यतां जीवितम्। हे गोपालक हे कृपाजलनिधे हे सिन्धुकन्यापते हे कंसान्तक हे गजेन्द्रकरुणापारेण हे माधवा हे रामानुज हे जगत्त्रयगुरो हे पुण्डरीकाक्ष माम् हे गोपीजननाथ पालय परं जानामि न त्वां विना। भक्तापाय भुजङ्गगारुडमणिस्त्रैलोक्यरक्षामणिः गोपीलोचन चातकाम्बुदमणिः सौन्दर्यमुद्रामणिः यः कान्तामणिरुक्मिणी घनकुचद्वन्द्वैकभूषामणिः श्रेयो देवशिखामणिर्दिशतु नो गोपालचूडामणिः। शत्रुच्छेदैकमन्त्रम् सकलमुपनिषद्वाक्यसम्पूज्यमन्त्रम् संसारोत्तारमन्त्रं समुपचिततमः सङ्घनिर्याणमन्त्रम् सर्वैश्वर्यैकमन्त्रम् व्यसनभुजगसन्दष्टसन्त्राणमन्त्रम् जिह्वे श्रीकृष्णमन्त्रम् जप जप सततम् जन्मसाफल्यमन्त्रम्। व्यामोहप्रशमौषधम् मुनिमनोवृत्तिप्रवृत्त्यौषधम् दैत्येन्द्रात्तिकरौषधम् त्रिभुवनी सञ्जीवनैकौषधम् भक्त्यात्यन्तहितौषधम् भवभयप्रध्वंसनैकौषधम् श्रेयः प्राप्तिकरौषधम् पिब मनः श्रीकृष्णदिव्यौषधम्। आम्नायाभ्यसनान्यरण्यरुदितम् वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधयः सर्वे हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्भोरुहसंस्मृतिर्विजयते देवः स नारायणः। श्रीमन्नामप्रोच्य नारायणाख्यम् केन प्रापुर्वाञ्छितं पापिनोऽपि हानः पूर्वं वाक्प्रवृत्ता न तस्मिन् तेन प्राप्तं गर्भवासादिदुःखम्। मज्जन्मनः फलमिदं मधुकैटभारे मत्प्रार्थनीय मदनुग्रह एष एव तद्भृत्य भृत्य परिचारक भृत्य भृत्य भृत्यस्य भृत्य इति मां स्मर लोकनाथ। नाथेन पुरुषोत्तमे त्रिजगतामेकाधिपे चेतसा सेव्ये स्वस्य पदस्य दातरि सुरे नारायणे तिष्ठति। यङ्कञ्चित् पुरुषाधमं कतिपयग्रामेशमल्पार्थदम् सेवायै मृगयामहे नरमहो मूकावराकावयम्। मदनपरिहरस्थितिं मदीये मनसि मुकुन्दपदारविन्दधाम्नि हरनयनकृशानुनाकृशोऽसि स्मरसि न चक्रपराक्रमं मुरारेः। तत्त्वं ब्रुवाणानि परं परस्मात्
मधुक्षरन्तीव सतां फलानि प्रावर्तय प्राञ्जलिरश्मिजिह्वे नामानि नारायणगोचराणि इदं शरीरं परिणामपेशलं पतत्यवश्यं श्लथसन्धिजच्छरम् किमौषधैः क्लिश्यसि मूढदुर्मते निरामयं कृष्णरसायनं पिब दारावाराकरवरसुता ते तनूजो विरिञ्चिः स्तोता वेदस्तव सुरगणो भृत्यवर्गः प्रसादः मुक्तिर्माया जगदविकलं तावकी देवकी ते माता मित्रं बलरिपुसुतस्त्वय्यतोऽन्यन्न जाने कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम् कृष्णे नामरशत्रवो विनिहताः कृष्णाय तुभ्यं नमः कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम् कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम् तत्त्वं प्रसीद भगवन् कुरु मय्यनाथे विष्णो कृपां परमकारुणिकः किल त्वम् संसारसागरनिमग्नमनन्तदीनमुद्धर्तुमर्हसि हरे पुरुषोत्तमोऽसि नमामि नारायणपादपङ्कजम् करोमि नारायणपूजनं सदा वदामि नारायणनाम निर्मलम् स्मरामि नारायणतत्त्वमव्ययम् श्रीनाथ नारायण वासुदेव श्रीकृष्ण भक्तप्रिय चक्रपाणे श्रीपद्मनाभाच्युत कैटभारे श्रीराम पद्माक्ष हरे मुरारे अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति वक्तुं समर्थोऽपि न वक्ति कश्चित् अहो जनानां व्यसनाभिमुख्यम् ध्यायन्ति ये विष्णुमनन्तमव्ययम् हृत्पद्ममध्ये सततं व्यवस्थितम् समाहितानां सतताभयप्रदम् ते यान्ति सिद्धिं परमां च वैष्णवीम् क्षीरसागरतरङ्गशीकरासारतारकितचारुमूर्तये भोगिभोगशयनीयशायिने माधवाय मधुविद्विषे नमः यस्य प्रियौ श्रुतिधरौ कविलोकवीरौ मित्रौ द्विजन्मपदपद्मशरावभूताम् तेनाम्बुजाक्षचरणाम्बुजषट्पदेन राज्ञा कृता कृतिरियं कुलशेखरेण कुम्भे पुनर्वसौ जातं केरळे चोळपट्टणे कौस्तुभांशं धराधीशं कुलशेखरमाश्रये मुकुन्दमाला सम्पूर्णा